इदानीं कालिदाससरस्वत्योर् मध्ये भवितुं सम्भाषणम् अहं सरोजा सह अवतरामि। सरोजा भगिनी सरस्वत्याः भागः स्वीकृतवती, अहं कालिदासस्य भागः स्वीकृतवान्। सम्भाषणमध्ये किञ्चित् दोषः अस्ति चेत् कृपया क्षम्यताम्। आरम्भं करोति। अम्बा, अहं तृषतोऽस्मि, किञ्चित् जलं दातुं शक्नोति वा? निश्चयेन, भवान् स्वयं परिचयं करोतु। लोके अहं महाकविः इति प्रख्यातः। किमर्थं मया मम परिचयः अस्यैः करणीयः? अहम् एको यात्री अस्मि। यात्री वा? लोके यात्री द्वयमेव अस्ति। एकः सूर्यः, अन्यः चन्द्रः। सदा सर्वदा इमामेव दिवारात्रौ यात्रां कुर्वन्तौ स्तः। एवं वा? तर्हि अहम् अतिथि अस्मि इति चिन्तयतु। अतिथि? अस्मिन् लोके अतिथि द्वयमेव अस्ति। एकः धनम्, अन्यत् यौवनम्। एतामेव कदा गच्छतः इति न ज्ञायते एव। अस्माकं जीवनस्य परिवर्तनं त्वरया भवति, कायस्य परिवर्तनं त्वरया भवति। अस्तु, अहमेकं क्षमी अस्मि। भवान् क्षमी वा? क्षमी द्वयमेव। एका भूमि, अन्यः वृक्षः। लोके जनाः सदा सर्वदा भूमिं पीडयन्ति। वृक्षः भवता शिलाखण्डैः प्रहर्यतामपि फलानि एव ददाति। आम्, अहं स्तब्धः। किं स्तब्धः? तद् तु असाध्यं। विश्वे स्तब्धजनः द्वयमेव भवति। एकः केशः, अन्यः नखः। प्रतिवारः कर्तयामः चेदपि तौ वर्धमानौ भवत एव। मम पिपासा वर्धमाना अस्मि। एषा जलं ददाति वा न वा? अहम् एको मूर्खः अस्मि। पर्याप्तं वा? मूर्खः वा? तदापि न। लोके मूर्खः द्वयमेव। एकः असमर्थः नृपः, अन्यः तु निश्चिन्तनेन राजस्तुतिं कुर्वन् मन्त्री एव। अहं पराजितः। भवती सामान्यग्रामीणा न। भवती का? अहं मा सरस्वती। ओ सरस्वती देवी, प्रणमामि प्रणमामि। वत्स कालिदास, त्वं बुद्धिमान्, किन्तु यस्मिन् विनम्रता अस्ति स एव जीवने सार्थकं प्राप्नोति। त्वं विनयशीलः विद्वान् भव, यशस्वी भव। नमः सर्वेभ्यः। धन्यवादः। बहु सम्यक् कविता छात्रा